श्री गणेशाय नमः। अथ श्री सूर्याष्टकम्। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोस्तुते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। बृंहितं तेजः पुञ्जं च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। बन्धूकपुष्पसङ्काशं हारकुण्डलभूषिताम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगतां नाथ ज्ञानविज्ञानमोक्षदां महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। सूर्याष्टकं पठेन् नित्यं ग्रहपीडाप्रणाशनम्। अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। आमिषं मधुपानं च यः करोति रविर्दिने सप्तजन्म भवेद्रोगी प्रतिजन्म दरिद्रता। स्त्रीतैलमधुमांसानि यस्त्यजेत्तु रविर्दिने न व्याधिः शोकदारिद्र्यं सूर्यलोकं स गच्छति। सूर्यदेवाय नमः। अथ श्री व्यासकृतं पितृस्तोत्रम्। जाबालिरुवाच गुरून् वद महाभागो वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजश्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः। पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पिता यस्य क्वचिद् रुष्टो न तस्य कस्यचिद् गतिः। जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित्। करोति सर्वदेवेशं पितरं चानुतप्य यः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं। जपादिविफलं तत्र दग्धक्षित्युक्तबीजवत् पित्रर्थे पुण्यकर्माणि
कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति यत्नात्तु पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुः स्तोत्रम् विष्णवे ब्रह्मणोदिताम् नाभिपद्मोद्भवो येन तुष्टावपितरं सताम् ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः सदापराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादियस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति श्रीपितृदेवाय नमः अथ श्री स्वधा स्तोत्र ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितां पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भावस्तिरो भावः सृष्टौ च प्रलये तव ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे
षट्प्रशस्ताश्च कर्मिणां पुरासि त्वं स्वधा गोपी गोलोके राधिका सखी धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता ध्वस्ता त्वं राधिका शापात् गोलोकाद् विश्वमागता कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया स्वाहा सा सुन्दरी गोपी पुरासीद् राधिका सखी रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा तस्याः शापेन सा ध्वस्ता गोलोकाद् विश्वमागता कृष्णालिङ्गनपुण्येन समभूद्वहनि कामिनी पवित्ररूपा परमा देव आद्यैर्वन्दिता नृभिः यन्नामोच्चारणेनैव नरो मुच्येत पातकात् या सुशीलाभिधा गोपी पुरासीद् राधिका सखी उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः प्रध्वस्ता सा च तच्छापात् गोलोकाद् विश्वमागता कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा सा प्रेयसी रतौ दक्षा प्रशस्ता सर्वकर्मसु उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता गोप्यो बभूस्तिस्रो वै स्वधा स्वाहा च दक्षिणा कर्मिणां कर्म पूर्णार्थं पुरा चैवेश्वरेच्छया इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत् स्वधा दिव्यै नमः। अथ श्री सूर्याष्टकम् आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं बृंहितं तेजः पुञ्जं च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहं बन्धूकपुष्पसङ्काशं हारकुण्डलभूषिताम् एकचक्रधरं देवं
तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगतां नाथ ज्ञानविज्ञानमोक्षदां महापापहरं देवं तं सूर्यं प्रणमाम्यहम् सूर्याष्टकं पठे नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत् आमिषं मधुपानं च यः करोति रविर्दिने सप्तजन्म भवेद्रोगी प्रतिजन्म दरिद्रता स्त्रीतैलमधुमांसानि यस्त्यजेत्तु रविर्दिने न व्याधिः शोकदारिद्र्यं सूर्यलोकं स गच्छति सूर्यदेवाय नमः। अथ श्री व्यासकृतं पितृस्तोत्रम् जाबालिरुवाच गुरून् वद महाभागो वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजश्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता यस्य क्वचिद् रुष्टो न तस्य कस्यचिद् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्य यः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धक्षित्युक्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति यत्नात्तु पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुः स्तोत्रम् विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टावपितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः सदापराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः
सम्भावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानतपो होम जपादियस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। श्रीपितृदेवाय नमः। अथ श्री स्वधा स्तोत्र। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां सलभेत् साध्वीं पुत्रं गुणान्वितां। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भावस्तिरो भावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां पुरासि त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता ध्वस्ता त्वं राधिका शापात् गोलोकाद् विश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया स्वाहा सा सुन्दरी गोपी पुरासीद् राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद् विश्वमागता। कृष्णालिङ्गनपुण्येन समभूद्वहनिकामिनी
पवित्ररूपा परमादेव आद्यैर्वन्दिता नृभिः यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीद् राधिका सखी उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः प्रध्वस्ता सा च तच्छापात् गोलोकाद् विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा सा प्रेयसी रतौ दक्षा प्रशस्ता सर्वकर्मसु उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा कर्मिणां कर्म पूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। स्वधा दिव्यै नमः। अथ श्री सूर्याष्टकम्। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। बृंहितं तेजः पुञ्जं च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहं। बन्धूकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं। तं सूर्यं जगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। तं सूर्यं जगतां नाथ ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम्। अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। आमिषं मधुपानं च यः करोति रविर्दिने सप्तजन्म भवेद्रोगी प्रतिजन्म दरिद्रता। स्त्रीतैलमधुमांसानि यस्त्यजेत्तु रविर्दिने न व्याधिः शोकदारिद्र्यं सूर्यलोकं स गच्छति। सूर्यदेवाय नमः। अथ श्री व्यासकृतं पितृस्तोत्रम्। जाबालिरुवाच गुरून् वद महाभाग
वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता यस्य क्वचिद् रुष्टो न तस्य कस्यचिद् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धक्षित्युक्तबीजवत् पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति यत्नात्तु पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टावपितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति श्रीपितृदेवाय नमः। अथ श्री स्वधा
स्तोत्रम् ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत् स्वधा स्वधा स्वधित्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा श्राद्धकाले स्वधा स्तोत्रम् यः शृणोति समाहितः लभेत् श्राद्धशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधित्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां सलभेत् साध्वीं पुत्रं गुणान्वितां पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भावस्तिरो भावः सृष्टौ च प्रलये तव ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां पुरासि त्वं स्वधा गोपी गोलोके राधिका सखी धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता ध्वस्ता त्वं राधिका शापात् गोलोकाद् विश्वमागता कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया स्वाहा सा सुन्दरी गोपी पुरासीद् राधिका सखी रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा तस्याः शापेन सा ध्वस्ता गोलोकाद् विश्वमागता कृष्णालिङ्गनपुण्येन समभूद्वहनि कामिनी पवित्ररूपा परमादेव आद्यैर्वन्दिता नृभिः यन्नामोच्चारणेनैव नरो मुच्येत पातकात् या सुशीलाभिधा गोपी पुरासीद् राधिका सखी उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः प्रध्वस्ता सा च तच्छापात् गोलोकाद् विश्वमागता कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा सा प्रेयसी रतौ दक्षा प्रशस्ता सर्वकर्मसु उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा कर्मिणां कर्म पूर्णार्थं पुरा चैवेश्वरेच्छया इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा पितृभ्यः प्रददौ
तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। स्वधादिव्यै नमः। अथ श्री सूर्याष्टकम्। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। बृंहितं तेजः पुञ्जं च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। बन्धूकपुष्पसङ्काशं हारकुण्डलभूषिताम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगतां नाथ ज्ञानविज्ञानमोक्षदां महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम्। अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। आमिषं मधुपानं च यः करोति रविर्दिने सप्तजन्म भवेद्रोगी प्रतिजन्म दरिद्रता। स्त्रीतैलमधुमांसानि यस्त्यजेत्तु रविर्दिने न व्याधिः शोकदारिद्र्यं सूर्यलोकं स गच्छति। सूर्यदेवाय नमः। अथ श्री व्यासकृतं पितृस्तोत्रम्। जाबालिरुवाच गुरून् वद महाभागो वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजश्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनाः स्मृताः। पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवताः। पिता यस्य क्वचिद् रुष्टो न तस्य कस्यचिद् गतिः। जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित्।
करोति सर्वदेवेशं पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धक्षित्युक्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति यत्नात्तु पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुः स्तोत्रम् विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टावपितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः सदापराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः सम्भावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति श्रीपितृदेवाय नमः अथ श्री स्वधा स्तोत्र ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां सलभेत् साध्वीं पुत्रं गुणान्वितां पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे नित्यानित्यसुखप्रदाय
नित्यस्वरूपासि गुणरूपासि सुरते आविर्भावस्तिरो भावः सृष्टौ च प्रलये तव ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां पुरासि त्वं स्वधा गोपी गोलोके राधिका सखी धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता ध्वस्ता त्वं राधिका शापात् गोलोकाद् विश्वमागता कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया स्वाहा सा सुन्दरी गोपी पुरासीद् राधिका सखी रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा तस्याः शापेन सा ध्वस्ता गोलोकाद् विश्वमागता कृष्णालिङ्गनपुण्येन समभूद्वहनि कामिनी पवित्ररूपा परमादेव आद्यैर्वन्दिता नृभिः यन्नामोच्चारणेनैव नरो मुच्येत पातकात् या सुशीलाभिधा गोपी पुरासीद् राधिका सखी उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः प्रध्वस्ता सा च तच्छापात् गोलोकाद् विश्वमागता कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा सा प्रेयसी रतौ दक्षा प्रशस्ता सर्वकर्मसु उवास दक्षिणे भर्तुर् दक्षिणा तेन कीर्तिता गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा कर्मिणां कर्म पूर्णार्थं पुरा चैवेश्वरेच्छया इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत् स्वधादिव्यै नमः। अथ श्री सूर्याष्टकम् आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं
बृंहितं तेजः पुञ्जं च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम् बन्धूकपुष्पसङ्काशं हारकुण्डलभूषिताम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगतां नाथ ज्ञानविज्ञानमोक्षदां महापापहरं देवं तं सूर्यं प्रणमाम्यहम् सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत् आमिषं मधुपानं च यः करोति रविर्दिने सप्तजन्म भवेद्रोगी प्रतिजन्म दरिद्रता स्त्रीतैलमधुमांसानि यस्त्यजेत्तु रविर्दिने न व्याधिः शोकदारिद्र्यं सूर्यलोकं स गच्छति सूर्यदेवाय नमः। अथ श्री व्यासकृतं पितृस्तोत्रम् जाबालिरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजश्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजनः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता यस्य क्वचिद् रुष्टो न तस्य कस्यचिद् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्य यः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धक्षित्युक्तबीजवत् पित्रार्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति यत्नात्तु पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुः स्तोत्रम् विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टावपितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने
सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादियस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति श्रीपितृदेवाय नमः अथ श्री स्वधा स्तोत्र ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां सलभेत् साध्वीं पुत्रं गुणान्वितां पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे नित्यानित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भावस्तिरो भावः सृष्टौ च प्रलये तव ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां पुरासि त्वं स्वधा गोपी गोलोके राधिका सखी धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता ध्वस्ता त्वं राधिका शापात् गोलोकाद् विश्वमागता कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया स्वाहा सा सुन्दरी गोपी पुरासीद् राधिका सखी रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता कृष्णेन सार्धं सुचिरं
वसन्ते रासमण्डले प्रमत्तासुरते श्लिष्टा दृष्टा साराधया पुरा तस्याः शापेन साध्वस्ता गोलोकाद्विश्वमागता कृष्णालिङ्गनपुण्येन समभूद्वहनिकामिनी पवित्ररूपा परमादेव आद्यैर्वन्दिता नृभिः यन्नामोच्चारणेनैव नरो मुच्येत पातकात् या सुशीलाभिधा गोपी पुरासीद् राधिका सखी उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः प्रध्वस्ता सा च तच्छापात् गोलोकाद्विश्वमागता कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा सा प्रेयसी रतौ दक्षा प्रशस्ता सर्वकर्मसु उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा कर्मिणां कर्म पूर्णार्थं पुरा चैवेश्वरेच्छया इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत् स्वधा दिव्यै नमः।